नमस्ते शुभसन्ध्या। OSSTT परीक्षा तु इदानीं समाप्ता। इदानीं सर्वेषाम् एकमेव लक्ष्यमस्ति, तदस्ति काण्टाक्ट् टीचर् निमित्तम्। अस्य परीक्षा भविष्यति आगामि मासस्य प्रथम अथवा द्वितीयसप्ताहे। तदर्थम् अद्य आरभ्य वयं प्रतिदिनम् एतस्य अभ्यासं कुर्मः। प्रतिदिनं संस्कृतं पठामः, पुनश्च सामान्यविषयाः अपि पठामः। ये केपि OSST निमित्तम् अस्माकं चैनल मध्ये वीडियो पश्यन्तः आसन् ते जानन्ति एव, अस्माकं संस्कृतविषयात् बहवः प्रश्नाः एव परीक्षासु आसीत्। एकं वीडियो अहम् अन्तिमचरणे कृतवान्, संस्कृत की नोट्स् इति। तस्मात् सन्दर्भात् संस्कृत पेडागोजी मध्ये बहवः प्रश्नाः आसन्। इतोपि एकं वीडियो आसीत् संस्कृतकवीनाम् अवदानं, यस्मात् सन्दर्भात् प्रायः 10तः 9 अङ्कान् एव आसीत् एव। कवीनां सन्दर्भे 10 प्रश्नाः आसन्, तेषु 9 प्रश्नाः तद् वीडियोतः एव आसीत्। यदि भवन्तः विश्वासं न कुर्वन्ति तर्हि ऐ बटन् मध्ये प्लेलिस्ट् अस्ति, तत्र गत्वा संस्कृतकवीनाम् अवदानं पुनश्च अन्यमेकं संस्कृत की नोट् इति अस्ति, वीडियो द्वयमपि द्रष्टुम् अर्हन्ति। अनन्तरं प्रश्नपत्रमपि भवन्तः द्रष्टुम् अर्हन्ति, कस्मात् सन्दर्भात् कियत् प्रश्नः अस्ति इति विषये। अस्तु, इदानीं प्रारम्भं कुर्मः एव। अद्यतनविषयः अस्ति अस्माकं यत् काण्टाक्ट् टीचर् मध्ये द्वितीयपत्रम् अस्ति, यत्र संस्कृतविषयः एव अस्ति, क्लासिकल् टीचर् संस्कृत। तदर्थं के विषयाः अस्माकं पठनीयाः, पुनश्च केषां विषये अस्माकम् अधिकध्यानेन सह पठनीयम् इत्यादि विषये अपि अत्र चर्चां कुर्मः। सम्पूर्णरूपेण संस्कृत सिलेबस् इत्यस्य अनालिसिस् कुर्मः, विश्लेषणं कुर्मः, जानीमः कस्मिन् क्षेत्रे अस्माकम् अधिकं कष्टं करणीयं, कस्मिन् क्षेत्रे न्यूनं करणीयं। प्रथम पेपर् मध्ये किं किम् अस्माकं पठनं भविष्यति, कस्मिन् सन्दर्भे पठामः इत्यादि विषये पूर्वम् एकं वीडियो जातः, तद् भवन्तः ऐ बटन् तः प्राप्तुम् अर्हन्ति। संस्कृतसन्दर्भीय यत् वीडियो तत्सर्वं भवन्तः प्रातःकाले एव प्राप्स्यन्ति, अन्यसामान्यविषयाः सायङ्काले प्राप्स्यन्ति। अस्तु, प्रारम्भं कुर्मः प्रारम्भिकसमये। इदानीम् एका सूचना अत्र दातुम् इच्छामि। ये केपि संस्कृतनूतनाः सन्ति, ये संस्कृतं पठितुम् इच्छन्ति किन्तु तेषां समीपे अवसरः न सन्ति, अतः तेषां कृते संस्कृतभारतीपक्षतः एका उत्तमयोजना अस्ति, यस्याः नाम वर्तते पत्राचारद्वारा संस्कृतम्। अत्र 4 पुस्तकानि सन्ति, प्रवेशः, परिचयः, शिक्षा, कोविद। अनेन माध्यमेन जनाः संस्कृतं पठन्ति। एतानि पुस्तकानि अपि 12 भाषासु अपि अनुदितानि अपि सन्ति। अतः भवन्तः एतस्मिन् विषये अधिकं ज्ञातुं संस्कृतभारती इति चैनल् मध्ये अपि भवन्तः गन्तुम् अर्हन्ति। इतः अपि भवन्तः एतस्मिन् विषये अपि सम्यक् रूपेण ज्ञास्यन्ति। अन्यथा निकटस्थ संस्कृतभारती कार्यालयेन साकम् अपि सम्पर्कं कर्तुम् अर्हन्ति। प्रारम्भिकसमये पश्यामः, काण्टाक्ट् टीचर् निमित्तम् अस्माकं क्वालिफै कियत् आवश्यकम्। एतत् एवम् अस्ति, अत्र उत्तम अङ्कान् आनेतव्यं, पुनश्च क्वालिफै अपि भवितव्यं। यथा पेपर् 1 मध्ये यदि कश्चन उत्तीर्णः न भवति तर्हि पेपर् 2 मध्ये अपि तस्य प्रश्नपत्रस्य अपि संशोधनं न भवति। अतः अत्र ध्यानम् अस्माकं दातव्यं, कस्मिन् क्षेत्रे कियत् अङ्कान् आनेतव्यं, पुनश्च कस्मिन् क्षेत्रे उच्चकोटिरप्रदर्शनमपि करणीयं। प्रारम्भिकसमये भवन्तः जानन्ति कंप्यूटर बेस्ड कॉम्पिटिटिव एग्जामिनेशन भविष्यति, अर्थात् परीक्षा भविष्यति। कंप्यूटर माध्यमेन एव परीक्षा प्रचलिष्यति। कश्चन नूनमेव प्रथमपत्रे 25% मार्क् आनेतव्यमस्ति एव। यदि सः 25% न आनयति तर्हि सः तस्य द्वितीयप्रश्नपत्रस्य अपि संशोधनं न भवति। अतः 25% अवश्यं पेपर् 1 मध्ये आनेतव्यं। यदि सः SC ST PWD कैटेगरी मध्ये अस्ति तर्हि सः नूनं तत्र 20% अङ्कान् आनेतव्यं। तथैव पेपर् 2 मध्ये 35% अवश्यम् आनेतव्यम्, अन्यथा सः क्वालिफै एव न भवति। क्वालिफै अनन्तरमेव किं भवति, सः रेङ्किङ्ग् अनुसारमेव सः नियुक्तिनिमित्तं सुयोगं प्राप्नोति। इदानीं पश्यामः, क्लासिकल् टीचर् संस्कृतमध्ये के विषयाः सन्ति। प्रारम्भिकसमये भवन्तः जानन्ति एव, प्रायः सर्वे विषयाः OSST मध्ये यत् वयं पठितवन्तः तदनुगुणमेव सन्ति। अतः क्लासिकल् टीचर् संस्कृतमध्ये मुख्यतः विषयद्वयम् अस्ति, शिक्षादानपद्धति पुनश्च भाषाज्ञानं। शिक्षादानपद्धति मध्ये अस्ति
किमर्थं संस्कृतं पठनीयं, संस्कृतपठनेन कः लाभः, माध्यमिकस्तरे संस्कृतं, भाषाशिक्षणपद्धतिः इत्यादि विषये, भाषाज्ञाने अनुच्छेदः, व्याकरणज्ञानं, संस्कृतकवीनां दानम् इत्यादि विषये वर्णितः अस्ति। किञ्चित् विस्तृतरूपेण अत्र पश्यामः। शिक्षादानपद्धतिं पश्यन्तु। शिक्षादानपद्धतिमध्ये प्रथम यूनिट् मध्ये अस्ति लर्निंग संस्कृत अर्थात् संस्कृतशिक्षणसन्दर्भे, यत्र संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं महत्त्वं विषये जानीमः, माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं विषये जानीमः, संस्कृतशिक्षायाः सुगमं कौशलं विषये जानीमः, के कौशलानि सन्ति, इतोपि भाषाशिक्षणाय यानि 4 कौशलानि सन्ति, श्रवणं, वाचनं, पठनं, लेखनम् इत्यादि सन्दर्भे अपि पठामः। प्रायः एते विषयाः OSST मध्ये अपि वयं पठितवन्तः, तथापि OSST मध्ये बहु सरलाः प्रश्नाः आगच्छन्ति, किन्तु काण्टाक्ट् टीचर् मध्ये बहु कठिनाः प्रश्नाः आगमिष्यन्ति। अतः वयं किञ्चित् इतोपि अधिकं ध्यानेन सह पठामः, येन वयम् अधिकान् अङ्कान् अपि आनेतुं समर्थाः भवामः। अतः प्रथमसन्दर्भे प्रायः सरलाः विषयाः एव सन्ति। संस्कृतशिक्षणस्य उद्देश्यं पुनश्च महत्त्वं, माध्यमिकस्तरे संस्कृतशिक्षायाः किं महत्त्वम् अस्ति, संस्कृतशिक्षायाः सुगमं कौशलम्, इतोपि यानि भाषाशिक्षणस्य 4 कौशलानि सन्ति तेषु एव विषयेषु अत्र वर्णितः अस्ति। अग्रिमः अस्ति द्वितीय यूनिट् मध्ये भाषाशिक्षा अर्थात् लाङ्ग्वेज् टीचिङ्ग् निमित्तं ये पद्धतयः सन्ति, याः पद्धतयः सन्ति तासां विषये। प्रथमे अस्ति एव व्याकरण अनुवादपद्धति। अनुवादपद्धति जानन्ति एव, 4 भागेषु विभक्ता वर्तते। प्रत्यक्षपद्धति डैरेक्ट् मेथड् भवति, परोक्षपद्धति प्रत्यक्षपद्धति गद्यशिक्षणे भवति, परोक्षपद्धति पद्यशिक्षणे भवति। अन्वयपद्धति अपि दण्डान्वय, खण्डान्वय इत्यादि विषये अपि पठामः। आरोहपद्धति पुनः तस्य पद्धत्याः अपि गुणाः दोषाः विषये अपि चर्चां कुर्मः। अवरोहपद्धति एतस्मिन् विषये अवरोहपद्धति भवति निगमनपद्धति, आरोहपद्धति भवति आगमनपद्धति, यत् सामान्य हिन्दीभाषया अथवा मातृभाषया वदामः। अतः एतेषु विषयेषु अपि पठामः। आरोह अवरोहपद्धति मूलतः एव व्याकरणशिक्षणे व्यवहारं भवति, अतः कथं व्यवहारं भवति, एतस्य के गुणाः सन्ति, एतस्याः पद्धत्यै के दोषाः सन्ति इत्यादि सर्वेषु विषयेषु अपि वयं पठामः। कस्य पुस्तकस्य अपि मार्गदर्शनम् अस्माकं नेतव्यं, तस्मिन् विषये अपि अत्र चर्चां करोमि। तृतीय यूनिट् मध्ये अस्ति भाषासाहित्यशिक्षणपद्धतयः। भाषासाहित्यशिक्षणाय ये केऽपि पद्धतयः सन्ति तेषां विषये अपि अत्र चर्चां कुर्मः। यथा गद्यशिक्षणाय काः पद्धतयः उत्तमाः सन्ति, पुनश्च पद्यशिक्षणाय काः पद्धतयः उत्तमाः सन्ति, यथा पद्यशिक्षणाय अन्वयपद्धति, दण्डान्वय, खण्डान्वय पद्धति, एतेषां विषये एव चर्चा भविष्यति। एतेषां के गुणाः सन्ति, के दोषाः सन्ति इत्यादि विषये अपि आमूलचूलतः एव वयं चर्चां कुर्मः एव। गद्यशिक्षणस्य किं लक्ष्यमस्ति, एतस्य महत्त्वं किम् अस्ति, गद्यशिक्षणे कस्याः पद्धत्याः प्रयोगः भवति, गुणाः के सन्ति, के दोषाः सन्ति, सर्वेषु विषयेषु अपि भाषासाहित्यशिक्षणप्रशिक्षणविषये जानीमः। इतोपि संस्कृत पेडागोजितः एव यत् अस्ति, अर्थात् संस्कृतशिक्षणसन्दर्भात् यद् भवति परीक्षणं पुनश्च मूल्याङ्कनं, कश्चन महत्त्वपूर्ण अंशः वर्तते। यः अंशः प्रायः सामान्य पेडागोजि मध्ये अपि आगच्छति एव, अतः एतस्मिन् विषये अपि मूल्याङ्कनं पुनश्च प्रशिक्षणं, परीक्षणं विषये अपि वयं पश्यामः। मूल्याङ्कनस्य किम् अर्थम् अस्ति, परीक्षणस्य किं महत्त्वम् अस्ति इत्यादि सन्दर्भे अपि चर्चां कुर्मः। एते एव आसन् केचन अंशाः, उप अंशाः संस्कृतशिक्षणस्य एव। अग्रे पश्यामः व्याकरणसन्दर्भात् ग्रुप् बी मध्ये अस्ति। अत्र संस्कृतभाषायाः मौलिकज्ञानस्य परीक्षणं भवति। यथा सन्दर्भगतप्रश्नाः, कश्चन अनुच्छेदः भवति, अनुच्छेदात् एव प्रश्नाः आगच्छन्ति। एकः दृष्ट्वा सन्दर्भगतप्रश्नाः, पुनश्च एकः कश्चन अनुच्छेदः भवति, स अनुच्छेदः कदाचित् पञ्चतन्त्रः हितोपदेशात् भवति। एतादृशात् ग्रन्थात् एव प्रश्नः, एतादृशात् तन्त्रात् एव एक लघु लघु कथाखण्डं तत्र स्थापयन्ति। तस्मात् सन्दर्भात् एव कश्चन सन्धिविच्छेदसम्बन्धीय एकः प्रश्नः, समाससन्दर्भात् एकः प्रश्नः, कारकसन्दर्भात् एकः प्रश्नः, एकस्य शब्दस्य अर्थः, पुनश्च प्रकृतिप्रत्ययसन्दर्भात् एकः प्रश्नः, एवं प्रकारेण 5 प्रश्नाः भवन्ति एव। अतः भवन्तः एतत्सु विषयेषु चर्चां कर्तुं
अर्हन्ति। एतस्मिन् विषये अपि वयम् अग्रिमदिवसे अपि चर्चां कुर्मः। तथैव पद्यसन्दर्भात् एतत्तु आसीत् गद्यसन्दर्भात्। पद्यसन्दर्भे के प्रश्नाः सन्ति यथा रघुवंशात् भवतु अथवा मेघदूतात् भवतु, एतस्मात् अपि कश्चन अंशम् आगच्छति, वाक्यद्वयम् अथवा वाक्यचतुष्टयम् आगच्छति। ततः अपि प्रश्नः तादृशाः एव भवन्ति। कस्यचित् शब्दस्य अर्थः कुत्र पृच्छति, सन्धिज्ञानं पृच्छति, कारकज्ञानं पृच्छति। अतः विद्यालयस्तरीयाः एव ये व्याकरण अंशाः सन्ति ते एव अत्र प्रायतः आगच्छन्ति। पुनश्च भाषागतविषयाः यत्र शब्दरूपमेव आगच्छति, प्रायतः अकारान्त, आकारान्त, ईकारान्त, उकारान्त, एवं प्रकारेण बहवः एव प्रश्नाः आगच्छन्ति। यदा कदा भवन्तः विगतचतुर्षु वर्षस्य एव यदि मूल्याङ्कनं कुर्वन्ति ओषष्टिपरीक्षायाः, प्रायतः तत्र अकारान्त आकारान्त एव प्रश्नाः एव आगच्छन्ति, इकारान्त अपि आगच्छन्ति। अतः शब्दरूपसन्दर्भात् अपि एकः एव प्रश्नः प्रायतः भवति एव। विशेषणसर्वनामात् अपि तथैव। यथा विशेषणसर्वनामे सर्व, तद्, यद्, किम्, इदम्, अस्मद्, युष्मद्। संख्यावाचकशब्दे एकं, द्वे, त्रि, अत्र क्षम्यताम्, अत्र कोमा नास्ति, द्वि, त्रि, चतुर्, पञ्च, षट्, एवं प्रकारेण अपि प्रश्नाः भवन्ति। गुणवाचकात् प्रथम, द्वितीय इत्यादि प्रश्नाः भवन्ति, तृतीय, चतुर्थी एवम् आगच्छति। शब्दनिर्माणम् उपसर्ग कृदन्तसन्दर्भात् अपि प्रश्नाः भवन्ति। पुनश्च शब्दज्ञानाय अपि व्याकरणगतपरिभाषिकाः यथा इको यण अचि इति सूत्रस्य कः अर्थः, एवं उपधा इति शब्दस्य कः अर्थः। अतः पारिभाषिका अर्थात् कस्यचित् सूत्रस्य अपि अर्थमपि पृच्छति। एतस्मात् सन्दर्भात् अपि परीक्षायां 10 अङ्काः आगच्छन्ति। अत्यन्तं सरलाः प्रश्नाः भवन्ति। अतः यदि भवन्तः बालानां कृते यत् पुस्तकं भवति व्याकरणपुस्तकं, तस्य यदि अनुकरणं कुर्वन्ति चेत् अवश्यमेव उत्तमान् अङ्कान् आनेतुं समर्थाः भवन्ति। तथैव सन्धिविच्छेदात् अपि प्रश्नः भवति, णत्वविधि सत्त्वविधि, एतस्मात् सन्दर्भात् अपि शुद्धं रूपमपि पृच्छति। अग्रे पश्यामः, षष्ठ अन्वितिः भवति संस्कृतसाहित्यक्षेत्रे कवीनाम् अवदानम्। एषः कश्चन अंशः अत्यन्तं महत्त्वपूर्णः भवति। एतस्मात् सन्दर्भात् अहं विगतदिने नाम एकं वीडियों कृतवान् ओषष्टिपरीक्षायां। तस्मात् सन्दर्भात् एव नवप्रश्नः साक्षात् एव परीक्षायाम् आसीत् एव। बहु महत्त्वपूर्णः भागः भवति। अतः एतस्मिन् सन्दर्भे भवन्तः अवश्यम् उत्तमान् अङ्कान् आनेतुम् अर्हन्ति। तत्र प्रायतः एव पृच्छति कः कवि किं पुस्तकं रचितवान्, अथवा तस्य कस्यचित् पुस्तकस्य नायक अथवा नायिकायाः नाम अथवा तस्य जन्मशताब्दी इत्यादि विषये सामान्यप्रश्नाः भवन्ति। तत्र मूलतः भासः, कालिदासः, भवभूतिः, क्षम्यताम् अत्र भावः अभवत्, भवभूतिः, दण्डी, वाणभट्टः, भर्तृहरिः, जयदेवः, विक्रमभट्टः, श्रीहर्षः, एतेषां कवीनां सन्दर्भात् एव प्रश्नाः आगच्छन्ति। अतः इमे विषयाः अपि अत्यन्तं महत्त्वपूर्णाः भवन्ति। एतेषां तु पूर्वमेव कृतीनां विषये एव उक्तवान्, किन्तु इदानीम् एतेषां कृतीनाम् अपि एकस्य अंशस्य विषये अपि चर्चां कुर्मः। यथा अभिज्ञानशाकुन्तलम् अस्ति, अभिज्ञानशाकुन्तलं विषये अपि सामान्यरूपेण चर्चां कुर्मः। अतः एषः भागः अपि अत्यन्तं महत्त्वपूर्णं भवति। एतस्मिन् विषये अपि चर्चामपि कुर्मः एव वयम्। अग्रे अस्ति, इदानीं अहं दर्शयामि कान् पुस्तकान् वयं पठामः। एतदर्थं वयं कान् पुस्तकान् पठामः येन वयं सफलताम् अवश्यं प्राप्तुम् अर्हामः। सामान्यरूपेण संस्कृतवल्लरी, संस्कृतसाहित्यमञ्जरी। संस्कृतवल्लरी पुस्तकं नवमश्रेणीकक्षायाः छात्राणां कृते एव उपलब्धः अस्ति। पुनश्च संस्कृतसाहित्यवल्लरी इति पुस्तकं दशमश्रेणीछात्राणां कृते एव उपलब्धः अस्ति, 9th पुनश्च 10th। यतोहि एतस्मात् सन्दर्भात् एव प्रायः अनुच्छेदः भागः आगच्छति। गद्यभागस्य यः अनुच्छेदः भवति, स अनुच्छेदः नवमीकक्षायाः अथवा दशमीकक्षायाः पुस्तकात् एव आगच्छति। अतः भवन्तः एतत् पुस्तकद्वयम् अवश्यं मुखस्थमेव कुर्वन्तु। कदाचित् एतस्मात् सन्दर्भात् अपि कारकविभक्तयः अपि आगच्छन्ति, सन्धिविच्छेदाः अपि आगच्छन्ति। अग्रे अस्ति एकं क्षणं, अन्यमेकं विषयमस्ति संस्कृतव्याकरणप्रदीपः, संस्कृतव्याकरणप्रकाशः। तथैव उत्कलसर्वकारस्य नवमी दशमी कक्षायाः एव व्याकरणपुस्तकद्वयम् अस्ति। एतस्मात् नवमी कक्षायाः संस्कृतपुस्तकात् आगच्छति सन्धि, पुनश्च कारकं, पुनश्च सत्त्वविधि णत्वविधि,
एते विषयाः एव एतस्मात् पुस्तकात् एव आगच्छन्ति। अतः भवन्तः एतस्य पुस्तकस्य अपि क्रयं कुर्वन्तु। दशमश्रेणी संस्कृतपुस्तकात् विषयाः भवन्ति समाससन्दर्भीय कृदन्त तद्धितसम्बन्धीय प्रश्नाः आगच्छन्ति। पुनश्च व्याकरणदर्पणः यदि किण्वन्ति चेत् इतोपि सम्यक् भवति। यदि भवन्तः एतद् नवमी दशमी कक्षायाः पुस्तकं न प्राप्नुवन्ति चेत् एतद् द्वादशी कक्षायाः पुस्तकं किण्वन्तु। एतद् व्याकरणदर्पणं भवति अत्यन्तमहत्त्वपूर्णपुस्तकम्, उत्कलसर्वकारपक्षतः एव प्रकाशितं भवति। अत्र शब्द धातु इत्यादि सर्वे विषयाः अत्र उपलब्धाः सन्ति। सन्धि कारक तद्धित सत्त्वविधि नत्वविधि तेषु सर्वेषु विषयेषु एव एतस्मिन् पुस्तके एव उल्लिखितः भवति। अग्रे अस्ति संस्कृतभाषाशिक्षण पुनश्च शिक्षादानम्, उत्कलसर्वकारतः पक्षतः एव प्रकाशितं भवति। एतत् सन्दर्भात् भवन्तः संस्कृतशिक्षणस्य उद्देश्यं भाषाशिक्षण इत्यादि विषये अपि पठितुम् अर्हन्ति। अग्रे अस्ति +2 +3 मध्ये ये विषयाः सन्ति एतत् पुस्तकमपि अस्माकं पठनीयं, यतोहि एतस्मात् एव पद्य अनुच्छेदात् एव प्रश्नाः भवितुम् अर्हन्ति। अतः भवन्तः यदि एते पुस्तकानि यदि सङ्ग्रहं कृत्वा एतेषां पुस्तकानां यदि मार्गदर्शनं स्वीकुर्वन्ति तर्हि निश्चयेन सफलतां प्राप्स्यन्ति। यत् लक्ष्यम् अस्ति 35%, किन्तु अस्माकं तु लक्ष्यं भवति एव संस्कृतविषये 60 तः 60 इति भवति अस्माकं लक्ष्यम् एवम् अस्ति, यत् 60 तः 60 एव यथा आगमिष्यति तदर्थमेव वयं प्रयासं कुर्मः, येन अस्माकं शिक्षाक्षेत्रे नियुक्तिक्षेत्रे अस्माकं स्थानं सुरक्षितं भविष्यति। अतः वयमपि अत्र प्रयासं कुर्मः, प्रतिदिनं प्रातःकाले एव एकमेकं वीडियो अपलोड् कुर्मः इति। तद् भवन्तः अपि प्रतिदिनम् अत्र पश्यन्तु, वीडियो अन्तिमपर्यन्तं पश्यन्तु। वीडियोस्य लिङ्क् प्राप्तुं भवन्तः सर्वदा तत्परः भवन्तु। यदि भवन्तः इदानीं टेलिग्राम् चैनल् मध्ये अस्माकं न सन्ति तर्हि टेलिग्राम् चैनल् मध्ये अपि प्रविशन्तु। मिलामः पुनः श्वः नूतनविषयेन सह कक्षायाः प्रारम्भं कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।